పిల్లలందరికీ సరస్వతి ద్వాదశనామ స్తోత్రము వారికి నేర్పించండి వారి చేత చదివించండి పెద్దలందరూ కూడా సరస్వతి ద్వాదశనామ స్తోత్రము చదవండి ద్వాదశ ద్వాదశనామాలు అంటే పన్నెండు నామాలు ఉంటాయి ఒక్క నిమిషంలో చదువుకోవచ్చు నేర్చుకుంటే కనుక పిల్లలందరూ చక్కగా నేర్చుకున్నారనుకోండి రోజు వారు చదువుతుంటే కనుక వారికి జ్ఞాపక శక్తి కూడా అధికంగా పెరుగుతూ ఉంటుంది కనుక పిల్లలందరి చేత ద్వాదశనామ స్తోత్రమును వారి చేత नेर्पञ्चि वारि नेर्पञ्चि वारिचेत चदिवचि अध श्रीसरस्वती द्वादशनामस्तोत्रम् सरस्वती त्वयं दृष्ट्या वीणा समायुक्ता विद्या दानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदादेवी चतुर्थं हंसवाहिनी पञ्चमं ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टम ब्रह्मचारिणी नवम बुद्धिदात्री च दशम वरदाइनी एकादश चंद्रकांती च्वादश भुवनेश्वरी द्वादशता नामानि त्रिसंध्यम यह पठे नरहा सर्वसिद्धिकरीत प्रसन्ना परमेश्वरी जिह्वाग्रे वसते नित्यं ब्रह्मरूपा सरस्वती इति सरस्वती द्वादशनामस्तोत्रम् सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदादेवी चतुर्थं हंसवाहिनी पञ्चमं जगती ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं चन्द्रकान्ती च द्वादशं भुवनेश्वरी द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी जिह्वाग्रे वसते नित्यं ब्रह्मरूपा सरस्वती इति सरस्वती द्वादशनामस्तोत्रम् सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं देवी चतुर्थं हंसवाहिनी पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टम ब्रह्मचारिणी नवम बुद्धिदात्री च दशम वरदाइनी एकादश चंद्रका द्वादश भुवनेश्वरी द्वादशता नामानि त्रिसंध्यम यह पठे नरहा सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी जिह्वाग्रे वसते नित्यं ब्रह्मरूपा सरस्वती इति सरस्वती द्वादशनामस्तोत्रम् सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदादेवी चतुर्थं हंसवाहिनी पञ्चमं जगती ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं चन्द्रकान्ति च द्वादशं भुवनेश्वरी द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी जिह्वाग्रे वसते नित्यं ब्रह्मरूपा सरस्वती इति सरस्वती द्वादशनामस्तोत्रम् सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं देवी चतुर्थं हंसवाहिनी पञ्चमं ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं चन्द्रकान्ति च द्वादशं भुवनेश्वरी द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी जिह्वाग्रे वसते नित्यं ब्रह्मरूपा सरस्वती इति सरस्वती द्वादशनामस्तोत्रम्